ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहरदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र वैदिकीं प्रक्रियां पठन्तः स्मः। अत्र अस्यां प्रक्रियायाम् अष्टाध्याय्याः अष्टमस्य अध्यायस्य अस्माकं क्रमे चतुर्थः पाठः गतपाठः प्रवृत्तः। तत्रापि विगतपाठे एचो प्रगृह्यस्यादूराद्धूते पूर्वस्यार्धस्यादुत्तरस्येदुतौ इति यत् सूत्रम् आरब्धं। किञ्च प्रश्नान्ताभिपूजितविचार्यमाणप्रत्यभिवादयाज्ञान्तेष्वेव इति च यत् परिगणनम् आरब्धं। तयोः अनयोः सूत्रवार्तिकयोः उदाहरणचर्चा अस्माभिः गते पाठे कृता। उदाहरणानि गते पाठे दृष्टानि। तत्र प्रश्नान्ते अगमाः पूर्वान् ग्रामान् अग्निभूत इति अग्निभूत इ एतदुदाहरणं दृष्टम्। अभिपूजिते करोषि पट उ विचार्यमाणे होतव्यं दीक्षितस्य गृह इ न होतव्यमिति। प्रत्यभिवादे आयुष्मानेधि अग्निभूत इ। ततः याज्ञान्ते स्तोमैर्विधेमाग्नया इ स्तोमैर्विधेमाग्नया इति पठितम्। ततः परिगणनं किं विष्णुभूते घातयिष्यामि त्वाम्। अत्र उक्ताः अर्थाः नान्तर्भवन्ति इति कृत्वा नाम येषां परिगणनं कृतमिति कृत्वा प्रकृते उक्तः प्लुतः अपि न भवति। ततः अदूराद्धूत इति न वक्तव्यं, पदान्तग्रहणं तु कर्तव्यम्। इह मा भूत् भद्रं करोषि गौरिति अप्रगृह्यस्य किं शोभे माले इति इमानि उदाहरणानि दृष्टानि। ततः आमन्त्रिते छन्दसि प्लुतविकारोऽयं वक्तव्यः इति अग्रे वार्तिकम् अस्माभिः पठितम्। अग्ना इपत्नी वः सम्बोधनस्य आमन्त्रितम् इति संज्ञा भवति। अतः तदुदाहरणम् अत्र दृष्टं सम्बोधनस्थम्। ततः तयोर्यवावचसंहितायाम् इति सूत्रे महान् विचारः सैद्धान्तिकः अपि कृतः। तत्र इदुतोः यकारवकारौ स्तः अचिसंहितायाम् इति सूत्रस्य अर्थः दृष्टः। अग्न याशा पट पाशा अग्न यन्त्रं पट उदकम् इमानि उदाहरणानि दृष्टानि। ततः दलकृत्यं पृच्छता अग्रे उपस्थापितं ग्रन्थकारेण अचि किम् अग्ना इ वरुणो संहितायां किम् अग्न इ इन्द्रः। संहितायाम् इति अध्यायसमाप्तेरधिकारः भवति इत्युक्तम्। ततः अस्य सूत्रस्य आरम्भस्य किं प्रयोजनम् अत्र तत्र उक्तम् इदुतोः असिद्धत्वात् अयमारम्भः अन्यथा यण न भवति। ततः उक्तं सवर्णदीर्घत्वस्य शाकल्यस्य च निवृत्त्यर्थः अयमारम्भः। परन्तु तत्र सवर्णदीर्घत्वस्य शाकल्यस्य च तु निवृत्तिः प्रकारान्तरेणापि सम्भवति इति कृत्वा वस्तुतः अस्य योगस्य आरम्भस्य प्रयोजनं तु तत्र
यवयोरसिद्धत्वात् उदात्तस्वरितयोर्यणः स्वरितोऽनुदात्तस्य इत्यस्य बाधनार्थो वा नाम तदर्थम् इदं सूत्रं भवति इत्युक्तम्। अत्र व्याख्यायां कृताः विचाराः क्रमशः अस्माभिः दृष्टाः। तदनन्तरं सूत्रं पठितं मतु असोरुसम्बुद्धौ छन्दसि इति। रु इति अविभक्तिको निर्देशः मत्वन्तस्य वस्वन्तस्य च रुः स्यात् इति अर्थः दृष्टः। अलोन्त्यस्य इति परिभाषया नकारस्य नाम नकारस्य इदं भवति इति भावः। इन्द्रमरुत्व इह पाहि सोमम् एतद् उदाहरणं दृष्टं। मरुत्व इति अत्र साधितम्। हरिवो असन्तस्य हरिवो मेदिनन्त्वा छन्दसीरः इति वक्तुम्। ततः सूत्रं पठितं दाश्वान् साह्वान् मीढ्वांश्च षष्ठाध्यायस्थम्। एते क्वस्वन्ताः निपात्यन्ते, क्वसु प्रत्ययान्ताः एते शब्दाः सूत्रे निपात्यन्ते इत्युक्तम्। तत्र दाश्वान् साह्वान् इति उदाहरणद्वयं सिद्धवत् कृत्य ततः अग्रे उक्तं मीढ्वस्तोकाय तनयाय मीढ्वान् इति इत्यत्र मीढ्वन् यः शब्दः तत्सम्बद्धमिदम् उदाहरणं भवति। तदनन्तरं वार्तिकमस्माभिः पठितं। तत्र वन उपसङ्ख्यानम् इति पठितं। नाम वन्नन्तस्यापि ऋत्वं भवति। तत्र वन् इत्यनेन वनिपोः सामान्येन ग्रहणं भवति इत्युक्तम्। अनुबन्धपरिभाषा तु नोपतिष्ठते। अनुबन्धस्य इह अनिर्देशात् नाम अत्र अनुबन्धः एव नास्ति इति कारणात्। यस्त्वायन्तं वसुना प्रातरित्वाः इति प्रातरित्वाः इति प्रयोगः अस्माभिः साधितः। इणः क्वनिप् भवति। अत्र क्व प्रातर उपपदे सति इणः क्वनिपि सति तत्र ह्रस्वस्य पिति कृति तुक् इति तुगागमे सति प्रातरित्वन् इति शब्दः सिद्धः भवति इति। तस्य प्रातरित्वः इति प्रयोगः साधितः ऋत्वविधानद्वारा। ततः उभयधरक्षु इति अग्रिमं सूत्रं पठितम्। अम्परे छविनकारस्य रुर्वा अम्परः छवेद परतः लभ्यते तदा न स्थाने ऋत्वं भवति इति। पशुंस्तांश्चक्रे इति अनुनासिकपक्षे पशुंस्तांश्चक्रेपि अनुस्वारपक्षेपि इदं रूपं भवति। अत्र अनुनासिकः पूर्वस्य तु वा अनुनासिकात् परोनुस्वारः इत्यादयः नियमाः ये सन्ति प्रकरणे पठिताः तेपि अत्र भवन्ति। यद्यपि मूले एकविधमेव रूपं प्रदत्तं वर्तते परन्तु उभयथा अपि अत्र रूपे सम्भवत एव इति भावः। ततः तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमस्माभिः पठिताः। प्रातरित्व इति प्रातरेतीति इणः अन्येभ्योऽपि दृश्यन्ते इति क्वनिप् ह्रस्वस्य पिति कृति तुक् तदाह इणः क्वनिपिति उभयथा नश्चव्यप्रशानिति तेनैव प्राप्ते विकल्पार्थं वचनं पशूंस्तांश्चक्रे इति पशून् तान् इति स्थिते नस्य रुः पूर्वत्र अत्रानुनासिकः इति वानुनासिकः तदा उत्तरत्र तु आतोट् नित्यमिति अनुनासिकः रेफस्य विसर्गः तस्य विसर्जनीयस्य इति सः इति एतावत् पर्यन्तः व्याख्याभागश्च अस्माभिः गते पाठे पठितः। अयम् अस्मत्क्रमे तत्र वैदिकप्रकरणस्यास्य अष्टमस्य अध्यायस्य चतुर्थः पाठः गतपाठः प्रवृत्तः अभूत्। अधुना तावत् वैदिक्याः प्रक्रियायाः अष्टमस्य अध्यायस्य अस्माकं क्रमे पञ्चमः पाठः तत्र आरब्धः भवति। अतः इदानीं वयम् अग्रिमं सूत्रं प्रति प्रविशामः। अग्रे सूत्रं भवति दीर्घादटिसमानपादे इति। अत्र दीर्घाद्
इति पञ्चमी विभक्तेः एकवचनान्तं भवति। अटि इति सप्तम्यन्तं, समानपादे इति सप्तम्यन्तम्। तत्र उभयथृक्षु इति सूत्रं पठितं खलु, तस्मात् सूत्रात् ऋक्षु इति अनुवर्तते। नश्छव्यप्रशाम् इत्यतः नः इत्यनुवर्तते। मतोऽसौ ऋसम्बुद्धौ छन्दसि इत्यतः रु इति च अनुवर्तते। समीचीनम्। ततः अपि च मतोऽसौ ऋसम्बुद्धौ छन्दसि इत्यतः रु इत्यनुवर्तते इत्युक्तं खलु। कः सूत्रार्थः इति चेत् मूले दीर्घात् नकारस्य रुर्वा स्यात् अटि तौ चेत् नाटौ एकपादस्थौ स्याताम्। दीर्घात् अटि समानपादे। पश्यन्तु अवधानेन। दीर्घात् परतः नकारः अपेक्षितः, तस्य ऋत्वं भवति अटि। अट् प्रत्याहारस्थः कश्चन वर्णः परतः अपेक्षितः तदा। तौ तौ कौ दीर्घः नकारश्च इति भावः। एकपादस्थौ स्याताम्, एकस्मिन्नेव पादे भवेताम्। व्याख्याता कथयति दीर्घादटि समानपादे एकपर्यायः समानशब्दः तदाह तौ चेन्नाटौ नकारः अट् च इति भावः। एकपादस्थौ इति नाटौ नकाराटौ नकारः अट् च इति भावः। एकस्मिन्नेव पादे अपेक्षितौ इति भावः। ततः उदाह्रियते देवान् अच्छासु पति। एवं खलु प्रकृते देवान् अच्छा इति भवति। दीर्घादटिसमानपादे इत्यनेन नकारस्य ऋत्वं भवति, र अवशिष्यते। देवार् अच्छा। ततः प्रकृते अत्र अनुनासिकः पूर्वस्य तु वा इत्यनेन अनुनासिकपक्षे देवांर् अच्छा इति भवति। ततः भोभगोभगो पूर्वस्य योषि इत्यनेन यत्त्वं, ततः लोपशाकल्यस्य इत्यनेन यकारस्य लोपः भवति। देवान् अच्छा सुमति इति प्रयोगः क्रियते। व्याख्याता अत्र किमपि न कथयति, अग्रे कथयति महान् इन्द्रो इति कथयति। देवान् अच्छा इत्यत्रापि कथयन्नस्ति, परन्तु युगपत् उदाहरणद्वयम् उक्तवान्। महान् इन्द्रो य ओजसा, तत्र देवान् अच्छा महान् इति नस्य रुः। महान् इति नास्ति, महान् इन्द्रः मूले। देवान् अच्छा महान् इति इत्यवस्थायां नस्य रु नाम नस्य ऋत्वं भवति इति अवगन्तव्यम्। आतोटिनित्यमिति नित्यम् अनुनासिकः। आतोटिनित्यं तद् सूत्रं तु अग्रे पठिष्यते, एवं खलु। परन्तु अस्तु, तर्हि आतोठिनित्यमित्यनेन नित्यम् अनुनासिकविधानं यदि, तर्हि तु अनुनासिकयुक्तमेव रूपमत्र स्यात् न वा। पूर्वं तर्हि अत्र अनुनासिकः पूर्वस्य तु वा इति न वक्तव्यं। तथा चेत् अनुनासिकात् परोनुस्वारः इति अनुस्वारयुक्तमपि एकं रूपं स्यात्। एवं किल। अतः महान् इन्द्रो य ओजसा, ऋत्वं यत्त्वं यलोपः, देवान् अच्छा इत्यत्र यथा तद्वत् अत्रापि सम्यक्। ततः अग्रे उभयथा इत्यनुवृत्तेर्नेह। नेहेति नाम आदित्यान् याचिषामहे इति।
कथयति एतेन महान् हि सः इति बहुवचनानां पाठोऽपि व्याख्यातः। आकरे तु महान् हि इत्युदाहृतं तच्छाखान्तरे अन्वेषणीयम्। एवं खलु। परन्तु मूले यः विचारः कृतः न उभयथा इत्यनुवृत्तेर्नेः, उभयथा इत्यस्य अनुवर्तनं यदि यत्र क्रियते अथवा अनुवृत्तेः कारणात् आदित्यान् याचिषामहे प्रकृतप्रयोगे आदित्याम् इत्यत्र दीर्घात् परतः विद्यमानस्य नकारस्य विकल्पेन ऋत्वं न भवति। एवं खलु। अटिपरतः अटप्रत्याहारस्थः वर्णः तु अत्रापि अस्ति एव। यकारः अट् प्रत्याहारे अन्तर्भवत्येव इति कारणात् इति अस्ति अत्र कश्चन विशेषः। अग्रिमं सूत्रमधुना वयं पठामः। आतोटिनित्यम् इति भवति। तत्र सूत्रे प्रथमं पदं भवति आतः, द्वितीयं भवति अटि, तृतीयं च भवति नित्यम् इति। आतः इति षष्ठ्यन्तम्, अटि इति सप्तम्यन्तं, नित्यम् इति च प्रथमान्तं भवति। प्रकृतसूत्रे मतुवसोरुसम्बुद्धौ छन्दसि इत्यतः रु इत्यनुवर्तते। अत्रानुनासिकः पूर्वस्य तु वा इत्यतः पूर्वस्य इत्यनुवर्तते। अनुनासिकः इत्यपि अनुवर्तते। संहितायाम् इति अधिकारः तु आन्तं गमिष्यति इति पूर्वम् उक्तमेव अस्ति। आम्, तर्हि कः सूत्रार्थः इति चेत् अटि परतः रोः पूर्वस्य अतः स्थाने, नाम परतः निमित्तत्वेन कः अपेक्षितः? अट् प्रत्याहारस्थः कोऽपि वर्णः अपेक्षितः। रोः पूर्वस्य अतः, नाम रु इत्येतस्मात् पूर्वं यः अकारः वर्तते पूर्वस्य अतः स्थाने, अतः न आतः स्थाने नित्यमनुनासिकः भवति। अनुनासिकविधानं प्रकृते नित्यतया भवति इति सूत्रस्य अर्थः भवति। सम्यक्। एवम् उदाहरणं द्रष्टव्यं वर्तते। महान् इन्द्रः इति अस्ति खलु। तत्र तु महान् इन्द्रः इति स्थितिः भवति। महान् इन्द्रः इत्यवस्थायाम् आतोटिनित्यं पश्यन्तु, नकारात् परतः अट्वर्णः अस्ति, इकारः, अपि च आतोटिनित्यम् इत्यनेन सूत्रेण प्रकृते आतोटिनित्यमिति सूत्रस्य प्रवृत्तेः अपि पूर्वं दीर्घः दटि समानपादे, दीर्घः नकारस्य रुर्वास्यात् अटि तौ चेन्नाटौ एकपादस्थौ स्यात्, तेन ऋत्वं भवति। महार् इन्द्रः, एवं खलु। ततः प्रकृते अटिपरिरोः पूर्वस्य अतः स्थाने नित्यम् अनुनासिकविधानम् आतोटिनित्यमित्यनेन सूत्रेण कर्तव्यं। सम्यक्। अतः महान् इन्द्रः, रु इत्यपि भवति, तस्य यत्त्वं लोपशाकल्यस्य इत्यनेन च लोपः अपि भवति इति द्रष्टव्यम्। समीचीनं। ततः अनन्तरम् अग्रे उच्यते मूले किम्? तैत्तिरीयास्तु अनुस्वारम् अधीयते। नाम ते अत्र अनुस्वारस्य पठनं कुर्वन्ति अथवा अनुस्वारम् अधीयते। तत्र छान्दसः व्यत्ययः इति प्राञ्चः। व्यत्ययेन तत्र अनुस्वारः अपि द्रष्टुं शक्यः। महान् इन्द्रः इत्यत्र छान्दसव्यत्ययद्वारा वैदिकः व्यत्ययः सः। एवञ्च सूत्रस्य फलं चिन्त्यं, नाम व्यत्ययेन एव यदि सिद्धं तर्हि सूत्रस्य किं फलं? व्याख्याता कथयति
एवञ्चेति विकल्पस्य एव व्यवस्थिततया प्रकृतसूत्रत्यागेन महल्लाघवं सूत्रारम्भे तु व्यत्ययोऽपि शरणीकरणीयः इति महान् क्लेश इति भावः। अतः नाम सूत्रस्य फलं चिन्त्यं, साक्षात् त्यक्तव्यम् अथवा सूत्रमनपेक्षितम् इति न उक्तवान् ग्रन्थकारः, फलं चिन्त्यम् इति तु उक्तवान्। समीचीनम् इति अयम् एतावान् कश्चन विशेषः आतोटिनित्यमिति सूत्रगतः भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति, स्वतवान् इत्युक्त्वा। तत्र समग्रं सूत्रं भवति स्वतवान् पायौ इति। तत्र स्वतवान् इति प्रथमाविभक्तेः एकवचनान्तं भवति। पायौ इति पायु इति शब्दस्य सप्तमीविभक्तेः एकवचनान्तं रूपं भवति। संहितायां तयोर्युवावचि-संहितायाम् इत्यतः संहितायाम् इत्यनुवर्तते। मतु वसो रुसम्बुद्धौ छन्दसि इत्यतः रु इत्यनुवर्तते। नश्चव्यप्रश्नान् इत्यतः नः इति च अनुवर्तते। शेषपूरणेन सूत्रार्थः उक्तः वर्तते। किं? रुर्वा। व्याख्याता सूत्रार्थं सूक्ष्मतया कथयति समग्रं। स्वतवान् इत्येतस्य नकारस्य रुर्वा नाम रुः विकल्पेन भवति। कदा? पायुशब्दे परे, नाम ततः परतः यदा पायु इति शब्दः भवति तदा। भुवस्तस्य स्वतवान् पायुरग्ने इति उदाहरणमस्ति। भुवस्तस्य स्वतवान् पायुरग्ने, एवं किल? स्वतवा इति व्याख्याता कथयति। तु इति सौत्रः धातुः, ततः असुन्, तु इति धातोः असुन् इति भवति। एवं खलु? धातोः गुणः अवादेशः तवस् इति जायते खलु, ततः विग्रहः क्रियते। स्वं तवो यस्य असौ, बहुव्रीहिद्वारा बहुव्रीहिसमासः अत्र समासत्वेन विगृह्यते। स्वं तवो यस्य असौ स्वतवान्, खलु? तर्हि अग्रे कथयति च व्याख्याता, दृक् स्वस्वतवसां छन्दसि, दृक् स्वतवसां छन्दसि इति नु तेन नुमागमः भवति। अतः प्रकृते स्थितिः का भवति? भुवस्तस्य स्वतवान् पायुरग्ने, स्वतवान् इति जायते। तर्हि स्वतवान् पायु इति अस्याम् अवस्थायां स्वतवान् पायौ इत्यनेन सूत्रेण रुत्वं भवति। ततः रुत्वा नाम नकारस्य स्थाने खलु रुत्वम्। अतः अनुनासिक नाम अत्र अनुनासिकः पूर्वस्य वा इति, अपि च अनुनासिकात् पूर्वमनुस्वारः इत्येवं रीत्या अत्र व्यवस्था भवति। अनुनासिकपक्षे तत्र नाम रेफस्य विसर्गः भवति। रु इत्यनेन यः रेफः लब्धः भवति तस्य विसर्गः भवति। यलोपार्थं तु प्रकृते निमित्तानि एव न सन्ति, यतः पकारः अशीनान्तर्भवति इति भावः। अतः स्वतवाः पायुरग्ने इति उदाहरणमत्र सिद्धं भवति। अग्रे दृक् स्वतवसां छन्दसि इति नो विधायकं सूत्रं तु अस्माभिः पूर्वं पठितमेव अस्ति। अग्रे किं कथयति? अग्रिमं सूत्रम् अधुना आरभ्यते। व्याख्याता तु अग्रिमसूत्रविषये किमपि न कथयति।
प्रत्युदाहरणचर्चां कुर्वन् अस्ति, तत्तु अग्रे करोति। वयं सूत्रं, तस्य अर्थम्, उदाहरणानि च पश्यामः। तृतीयाध्याये वयं पृष्टाः स्मः, गते पाठे एव। तृतीयपादे, अष्टमाध्यायस्य तृतीयपादे, अष्टमाध्यायस्य तृतीयपादस्य ऊनपञ्चाशं सूत्रम् अधुना प्रकृते आरब्धं भवति। सूत्रं भवति एवं: छन्दसि वा प्राम्रेडितयोः इति। अस्य पदच्छेदं सर्वादौ पश्यामः। छन्दसि इति सप्तमीविभक्तेः एकवचनान्तं भवति। वा इति अव्ययपदं भवति। ततः अप्राम्रेडितयोः सप्तमीविभक्तेः द्विवचनान्तं भवति। प्रश्च आम्रेडितञ्च प्राम्रेडिते, न प्राम्रेडिते, अप्राम्रेडिते, तयोः अप्राम्रेडितयोः इति एवं प्रकृते विग्रहः द्रष्टव्यः, नैतत्पुरुषः भवति। सम्यक्। प्रकृते सूत्रस्य अर्थः द्रष्टव्यः। तदर्थं प्रकृते किं किम् अनुवर्तते इति पश्यामः। कुप्वोः कफ्पौ च इत्यतः कुप्वोः इत्यनुवर्तते। सोपदादौ इत्यतः सः इत्यनुवर्तते। विसर्जनीयस्य सः इत्यतः विसर्जनीयस्य इति अनुवर्तते। संहितायां पदस्य इति एतत् अधिकारद्वयञ्च प्रकृते भवति। ततः कः सूत्रार्थः इति द्रष्टव्यम्। तत्र मूले कथयति: विसर्गस्य सो वा स्यात् कुप्वोः, प्रशब्दम् आम्रेडितञ्च वर्जयित्वा। एवं किल इति सूत्रस्य अर्थः। निमित्तानि सर्वाणि ज्ञातानि खलु, नाम कवर्गः अथवा अपवर्गः परतः अपेक्षितः। विसर्गस्य सत्वं भवति, विकल्पेन भवति, परन्तु परतः प्र इति नापेक्षितः। प्र इत्यत्रापि पवर्गः अस्ति खलु। अपि च कः नापेक्षितः? आम्रेडितसंज्ञकः वा कश्चन शब्दः नापेक्षितः। सम्यक् पश्यामः। उदाहरणम्: अग्नेत्रातर्ऋतस्कविः इति। सम्यक्। तत्र ऋतः कविः, ऋतः इत्यत्र विसर्गः यः अस्ति तस्य सत्वम् अत्र विहितं वर्तते। ऋतः कविः इत्यवस्थायां प्रकृतसूत्रेण छन्दसि वा प्राम्रेडितयोः इत्यनेन विसर्गस्य स्थाने विकल्पेन सकारविधानं कृतं। ऋतस्कविः। अतः पक्षे ऋतः कविः इत्यपि भवितुम् अर्हति एव। सम्यक्। अन्यथा वस्तुतः प्रकृते सत्वं न भवति, जिह्वामूलीयत्वं भवति इति भावः। एवं। ततः उदाहरणान्तरं पश्यामः। अन्यत् उदाहरणं प्रकृते वर्तते। गिरिर्न विश्वतस्पृथु। अत्र विश्वतः पृथु इत्यवस्थायां विश्वतः इत्यत्र यः विसर्गः वर्तते तस्य विसर्गस्य छन्दसि वा प्राम्रेडितयोः इत्यनेन विकल्पेन सत्वं भवति। विश्वतस्पृथुः इति रूपं सिद्धं भवति। नेह वसुनः पूर्व्यस्पति।
इत्यस्ति। तर्हि प्रकृते नाम सूत्रे किमुक्तं छन्दसि वाप्राम्रेडितयोः, छन्दसि वा अप्र आम्रेडितयोः इत्युक्तं। तर्हि वसुनः पूर्व्यस्पतिः, अत्र व्याख्यात्रा किमपि नोक्तम् अस्ति। यद्यपि प्रकृते वसुनः एतदनन्तरं प्र इति शब्दोऽपि नास्ति, किञ्च आम्रेडितसंज्ञकः अपि अत्र यः शब्दः भवति आम्रेडितसंज्ञकस्यापि प्रकृते प्रसङ्गः नास्ति। तथापि वा इत्युक्तं खलु, विभाषा एषा व्यवस्थितविभाषा इति स्वीकर्तुं शक्यते। व्यवस्थितविभाषा स्वीकरणकारणादेव प्रकृते वसुनः पूर्व्यस्पतिः इत्यत्र सत्सु सर्वेष्वपि निमित्तेषु विसर्गस्य सत्त्वं न भवति इति भावः। सम्यक्। अग्रे कथयति, अप्रेत्यादिकिं, तत्र अप्राम्रेडितयोः इत्युक्तं खलु। अतः अग्रे कथयति, अग्निः प्रविद्वान्। अत्र अग्निः इति विसर्गानन्तरं पवर्गः अस्ति सत्यं, परन्तु प्र इति शब्दः वर्तते। तस्मिन् प्र इति शब्दे परतः तु यः विषयः उक्तः सः न प्रवर्तते, नाम विसर्गस्य सत्त्वं न भवति, विसर्गः तथैव तिष्ठति इति भावः। समीचीनम्। अतः तत्र उदाहरणमिदं सिद्धं भवति। क्षन्तव्यं, प्रत्युदाहरणे प्रकृते विसर्गस्य सत्त्वं न भवति। आम्रेडिते परतः पश्यन्तु, उदाहरणं दत्तं परुष इति, तत्र व्याख्याता कथयन् अस्ति वीप्सायां द्विरुवचनम्, एवं खलु, नित्यवीप्सयोः इति द्विरुक्तप्रकरणे पठितं खलु। अतः प्रकृतिवीप्सायां द्विरुवचनं भवति। द्विरुवचनत्वात् प्रकृते परुष एतस्मात् द्विरुवचनं भवति। द्विरुवचनानन्तरं परतः आम्रेडितसंज्ञकः लभ्यते। यद्यपि प्रशब्दः नास्ति परतः, परन्तु पवर्गस्य पकारः अस्ति, परन्तु आम्रेडितघटकः सः पवर्गपकारः वर्तते इति कृत्वा तादृशे आम्रेडिते परतः पुरुष इति, नाम प्रथमः पुरुष इति शब्दः वर्तते, तस्य विसर्गस्य अनुस्वारः क्षन्तव्यः सत्त्वं न भवति, नाम सकारादेशः न भवति इति भावः। इति अयं कश्चन विशेषः प्रकृते वर्तते। अस्मिन् सूत्रे एतावानेव विशेषः वर्तते। अग्रिमं सूत्रं वयम् अधुना पठामः। तत्र व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति, कथयति कः करत् इति। मूले पश्यामश्चेत् समग्रं सूत्रं भवति एवं, कः करत करति कृधि कृतेष्वनदितेः इति। तत्र कः करति कृधि कृत, कथं विग्रहः कथमिति चेत् तत्र कश्च करत् च, परन्तु ततः पूर्वं प्रकृते कति पदानि सन्ति इति आदौ विचारयामः। कः करत करति कृति कृधि, क्षन्तव्यः, कः करत करति कृधि कृतेषु इति सप्तमीविभक्तेः बहुवचनान्तं पदं भवति। अनदितेः इति तत्र षष्ठीविभक्तेः एकवचनान्तं भवति। तत्रापि विग्रहः ज्ञेयः, न अदितिः अनदितिः तस्याः अनदितेः इति एवं रीत्या विग्रहः ज्ञातव्यः भवति।
तत्र करत् करति कृधि कृतेषु इति पदस्य विग्रहं पश्यामः। कश्च कर्त च करतिश्च कृधिश्च कृतञ्च कः करत करति कृधि कृतानि इति इतरेतरयोगद्वन्द्वः प्रकृते भवति। तेषु कः करत करति कृधि कृतेषु इत्येवम् इतरेतरयोगद्वन्द्वद्वन्द्वद्वारा इदम् एवं विगृह्यं कस करत करति कृधि एते चत्वारः अत्र सन्ति। कृत् इति पञ्चमः इत्यपि वर्तते शब्दः। छन्दसि वाप्रां रेडितयोः इत्यतः छन्दसि इत्यनुवर्तते। सोपदादौ इत्यतः सः इति अनुवर्तते। विसर्जनीयस्य सः इत्यतः विसर्जनीयस्य इत्यनुवर्तते। संहितायां पदस्य इत्यनयोः द्वयोः अधिकारः च प्रकृते वर्तते। समीचीनम् इति अनुवृत्तिविचारः कृतः। विसर्गं सूत्रस्य अर्थं पश्यामः। तत्र मूले तु उक्तं विसर्गस्य सः स्यात्। समग्रं सूत्रार्थः सम्यक्तया अत्र पूर्णतया ज्ञेयः चेत् नाम छन्दसि इति अनुवर्तते खलु, अतः वेदविषये गम्यमाने कः करत् करति कृधि अपि च कृत एतेषु शब्देषु परतः विसर्गस्य स्थाने सकारादेशः भवति। एवं खलु? परन्तु विसर्गात् पूर्वं प्रकृते विसर्गात् पूर्वम् अदितिशब्दः न भवेत् इति तत्र उक्तं खलु, अनदितेः इति। तस्मिन् विषये अवधानं कर्तव्यम्। समीचीनम्। अयं सूत्रार्थः। उदाहरणानि पश्यामः। व्याख्याता किं कथयति? कः करत करिति क्रियः लुङ् मन्त्रे घसःवर्णशवृद्धादिवृचिगृजनेभ्यो लेः इति सूत्रं पूर्वं पठितं खलु। इत्यादिना च्लेर् लुक् तिपि गुणः हल्यादिलोपः बहुलं छन्दस्य माङ्गयोगेऽपि इति अडभावः अट् न भवति इति कः इति शब्दं परिचाययन्नस्ति। सम्यक् अग्रे कथयति करदिति क्रियः एव लुङ् कृं रुद्रु रुहिभ्यश्छन्दसि चलेः अङ् रुद्रशोङ्गुणः इति गुणः एवं खलु इति करत् इत्येतस्मिन् विषये उक्तवान् खलु। अग्रे कथयति व्याख्याता तरतीति। वस्तुतः सूत्रे तु तरति नास्ति, करति इति अस्ति। अतः करति इति अत्र अवगन्तव्यं। कथयति लट् व्यत्ययेन शप्, तदनन्तरमस्ति कृधि, एवं खलु। कृधीति लोट् मेः हिः श्रु शृणु प्रुवृ कृभ्यश्छन्दसि इति हेर्धिरादेशः। अन्ते अस्ति कृत। कृत् इति क्रियः एव क्तः। सम्यक्। नाम कीदृशाः शब्दाः सूत्रे समस्तपदत्वेन पठिताः वर्तन्ते ते परिचायिताः। उदाहरणानि पश्यामः। प्रदिवो अपस्कः इत्यस्ति, एवं खलु। तर्हि प्रकृते अपस्कः इति प्रयोगः साधनीयः। कः इति उक्तमेव लुङः प्रयोगः भवति। सम्यक्। तत्र अपः इति पूर्वं पदं भवति, ततः परतः कः इति भवति। प्रकृतसूत्रेण अपः इत्यस्य यः विसर्गः वर्तते तस्य विसर्गस्य सत्वं भवति अपस्कः इति सिद्ध्यति। सम्यक्। अग्रे यथा नो वस्य सस्करत्। प्रयोगे करतशब्दे परतः तत्र वस्य सः इति शब्दस्य विसर्गस्य सत्वं भवति। करत् इति
कीदृशः प्रयोगः वर्तते इत्येतस्मिन् विषये व्याख्यात्र परिचयः कारितः एव। एवं खलु। अतः वस्य सः करत् इत्यवस्थायां वस्य सः इत्यत्र यः विसर्गः तस्य विसर्गस्य सत्वं भवति। वस्य सस्करत् इति सिद्धं भवति। सुपेशस्करति करति इति परतः सुपेशः इत्येतस्य विसर्गस्य सत्वं भवति। विषये सुपेशसस्करति एवं सुपेशसस्किरति सुपेशसस्करति करति इत्येवम्। अतः सुपेशसः करति इत्यवस्थायां विसर्गः भवति सुपेशसस्करति इति सिद्ध्यति। समीचीनं। ततः उरुणस्कृधि कृधिशब्दे परतः उरुणः कृधि इति स्थितिः भवति। कृधि इत्यस्यापि रूपसिद्धिः व्याख्यात्र स्मारिता परिचायिता। उरणः इत्यत्र विद्यमानः यः विसर्गः तस्य सत्वं भवति उरुणस्कृधि इति सिद्धं भवति। समीचीनं। ततः कृधि कृत इति अस्ति खलु अग्रे तत्सम्बद्धम् उदाहरणं भवति। सोमं न चारुं मघवत्सु न स्कृतम् इति। सोमं न चारुं मघवत्सु न स्कृतं। तर्हि प्रकृते न स्कृतं नः कृतमित्यवस्थायां कृत इति शब्दे परतः विसर्गस्य सत्वं भवति। न स्कृतम् इति सिद्ध्यति। सर्वत्र वयं पश्यन्तः स्मः कवर्गः परतः वर्तते अतः जिफामूलीयत्वं प्राप्तं भवति। परन्तु प्रकृतसूत्रद्वारा तत्र सत्वम् उच्यते। एवं खलु। अतः अयम् अत्र कश्चन भवति विशेषः। प्रत्युदाहरणं दलकृत्यम्। अनदितेः इति किं यथा नो अदितिः करत्। सम्यक्। अदितिशब्दस्य प्रतिषेधे सति अनदितेः अदिति इति अस्मात् परतः यः करत् इति शब्दः वर्तते तस्य विसर्गस्य सत्वं नाम अदितिः इति शब्दस्य विसर्गस्य सत्वं न भवति। अन्यथा अदितिस्करत् इति अनिष्टं रूपं भवति स्म। अदितिः करत् इत्येव यथा स्यात् तदर्थं प्रकृते अनदितेः इति दलनिवेशः सूत्रे कृतः वर्तते इति भावः। समीचीनम्। अग्रिमं सूत्रम् अधुना पठामः। तत्र व्याख्याता अपि किं कथयति पर्योज तत्तु प्रत्युदाहरणचर्चा वर्तते। नाम अग्रे यत् सूत्रम् अधुना पठनीयं तस्य प्रत्युदाहरणविषये एव साक्षात् कथयन्नस्ति व्याख्याता। सूत्रम् अस्ति पञ्चम्याः परावध्यर्थे इत्यस्ति। इदं साक्षात् अव्यवहितम् अग्रिममेव सूत्रं भवति गतसूत्रापेक्षया। पञ्चम्याः इति षष्ठीविभक्तेः एकवचनान्तं पदं भवति। परौ इति सप्तमीविभक्तेः एकवचनान्तं भवति। अध्यर्थे इति सप्तमीविभक्तेः एकवचनान्तं भवति। अधेः अर्थः अध्यर्थः तस्मिन् अध्यर्थे इति एवम् अत्र विग्रहः ज्ञातव्यः भवति। समीचीनम्। तर्हि प्रकृते किं किम् अनुवर्तते इति चेत् छन्दसि वाप्राम्रेडितयोः इत्यतः छन्दसि इत्यनुवर्तते। सोपदादौ इत्यतः सः इति अनुवर्तते। विसर्जनीयस्य सः इत्यतः विसर्जनीयस्य इत्यनुवर्तते। संहितायां पदस्य एतदधिकारद्वयं च अत्र लभ्यते। तयोर्युवावचसंहितायाम् इत्यतः संहितायाम् इति। कः सूत्रार्थः इति चेत् मूलं पश्यामः चेत् तत्र ज्ञायते
पञ्चमी विसर्गस्य सः स्यात्। पञ्चमी विभक्तिसम्बद्धः यः विसर्गः तस्य सत्वं भवति इत्यर्थः। स्यात् उपरि भवार्थे परिशब्दे परतः नाम तादृशः परि इति शब्दः परतः अपेक्षितः यस्य उपरि भवार्थः भवति। एवं खलु। उपरि भवार्थः अध्यर्थः भवति। सम्यक्। तर्हि किम् उदाहरणं भवेत् इति चेत् दिवस्परि प्रथमं यज्ञे परिशब्दः परतः वर्तते। दिवः इति पञ्चमी वर्तते। दिव ङसि इत्येतस्य अस् अवशिष्यते। दिव अस् दिवस्। परि इति परतः वर्तते। सकारस्य रुत्वं तस्य विसर्गः, तस्य विसर्गस्य सत्वं। दिवस्परि प्रथमं यज्ञे इति उदाहरणं सिद्धं भवति। सम्यक्। अध्यर्थे परिशब्दे परतः इति उच्यते। प्रत्युदाह्रियते। अध्यर्थे किं दिवस्पृथिव्याः पर्योजः। सम्यक्। प्रकृते परिशब्दः यः पृथिव्याः एतदनन्तरं यः परिशब्दः वर्तते सः अध्यर्थे नास्ति। सः परितः इति अर्थे वर्तते। व्याख्याता कथयति अत्र परिः सर्वतो भावे। सर्वतः इत्येतस्मिन् अर्थे अस्ति, अध्यर्थार्थे नास्ति इति कृत्वैव प्रकृते पृथिव्याः इत्यत्र यः विसर्गः वर्तते तस्य परिशब्दे परतः अपि विसर्गस्य सत्वं न भवति इति विशेषः। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। पातौ च मूलं पश्यामश्चेत् तत्र सूत्रं भवति पातौ च बहुलम् इति। अत्र पातौ इति सप्तम्यन्तं सप्तमी विभक्तेः एकवचनान्तं पदं भवति। च इति अव्ययपदं भवति। बहुलम् इति प्रथमान्तं भवति। साक्षात् गतसूत्रापेक्षया अव्यवहितम् अग्रिममेव इदमपि सूत्रं भवति। पञ्चम्याः परावध्यर्थे इत्यतः पञ्चम्याः इत्यनुवर्तते। छन्दसि वाप्रां रेडितयोः इत्यतः छन्दसि इत्यनुवर्तते। सोपदादौ इत्यतः सः इत्यनुवर्तते। विसर्जनीयस्य सः इत्यतः विसर्जनीयस्य इत्यनुवर्तते। संहितायां पदस्य इत्येतद् अधिकारद्वयं च अत्र लभ्यते। शेषपूर्णेन सूत्रार्थः उच्यते मूले पञ्चम्याः इत्येव। कः अर्थः? नाम वेदे पातु शब्दे परतः पञ्चमी विभक्तिसम्बद्धः यः विसर्गः तस्य बहुलं सकारादेशः भवति इति अर्थः। सम्यक्। सूर्यो नो दिवस्पातु। पातु शब्दः परतः वर्तते। पाधातोः लोटि पारक्षणार्थकस्य लोटि क्रियापदमिदं भवति। एवं खलु। अतः प्रकृते दिवस् इत्यत्र सस्यरुत्तविसर्गः सति दिवः पातु इति स्थितिः भवति। पञ्चमी विभक्त्याः अयं विसर्गः वर्तते। नाम ङसि इत्येतस्य अस् अवशिष्यते तस्य सकारस्य रुत्वं ततः विसर्गः च यदा क्रियते तदा अयं प्रयोगः सिद्धः भवति। अयं विसर्गः सिद्धः भवति। अस्य विसर्गस्य स्थाने सत्वं भवति। दिवस्पातु इति सिद्ध्यति। सम्यक्। सूर्यो नो दिवस्पातु। व्याख्याता कथयति क्वचित् पठ्यते पताविति। क्वचित् नाम पतौ च बहुलम् इति उच्यते। तथा चेत् उदाहरणं किम् इति द्रष्टव्यं खलु। व्याख्याता अग्रे कथयन्नस्ति धातुनिर्देश इति, परन्तु मूले धातुनिर्देश इति वचनं न दृश्यते। क्व पातौ च बहुलम् इत्यत्र। परन्तु अग्रिमा पङ्क्तिः एतत् सम्बद्धा अवश्यं वर्तते व्याख्यायां। का पङ्क्तिः? अन्ये तु उदाहरणपर्यालोचनया लोडान्तानुकरणं मन्यन्ते। नाम
लोडान्तानुकरणम् इदं वर्तते किं पातु इति। एकवारमत्र पाठभेदं पश्यामि सुबोधिनीव्याख्यायाः। सत्यं पाठभेदेपि धातुनिर्देशे इति दृश्यमानं वर्तते। यद् एतेन उच्यते खलु धातुनिर्देश इति व्याख्यात्र यत् कथयन् अस्ति, परन्तु मूले तु धातुनिर्देशसम्बद्धा चर्चा पातौ च बहुलमित्यत्र न दृश्यमाना वर्तते। अग्रिमा या पङ्क्तिः अस्ति तस्यां तु सम्बन्धः ज्ञायते। नाम अन्ये तु उदाहरणपर्यालोचनया लोडन्तानुकरणं मन्यन्ते। किं पातु इति शब्दं पातु शब्दः यः पठितः सः शब्दः लोडन्तानुकरणभूतः वर्तते इति केचन मन्यन्ते इत्युच्यते। सम्यक् इति अस्ति कश्चन विशेषः अस्मिन् सूत्रे। अग्रिमं सूत्रं पठामः। व्याख्याता कथयति, व्याख्याता इङ्गितं करोति षष्ठ्याः मूलं पश्यामश्चेत् षष्ठ्याः पतिपुत्रपृष्ठपारपदपयस्पोषेषु इति भवति सूत्रम्। षष्ठ्याः इति षष्ठीविभक्तेः एकवचनान्तं पदं भवति। पतिपुत्रपृष्ठपारपदपयस्पोषेषु इति सप्तमीविभक्तेः बहुवचनान्तं भवति। पातौ च बहुलम् इत्यतः बहुलम् इत्यनुवर्तते। छन्दसि वाप्रामेडितयोः इत्यतः छन्दसि इत्यनुवर्तते। सोपदादौ इत्यतः सः इत्यनुवर्तते। विसर्जनीयस्य सः इत्यतः विसर्जनीयस्य इत्यनुवर्तते। संहितायां पदस्य इत्यनयोः च अधिकारः अत्र सम्पद्यते। समस्तपदस्य विग्रहं पश्यामः। पतिपुत्रपृष्ठपारपदपयः पोष एते शब्दाः वर्तन्ते। एतेषाम् इतरेतरयोगद्वन्द्वः तत्र मूले दृश्यमानः वर्तते। समीचीनं। ततः प्रकृते सूत्रार्थः द्रष्टव्यः। मूले सूत्रार्थः न साक्षात् उदाहरणमेव उक्तं वर्तते। अस्माभिः सूत्रार्थः द्रष्टव्यः। छन्दसि अर्थात् वेदविषये पतिपुत्रपृष्ठपारपदपयः पोष येषु शब्देषु परतः षष्ठीविभक्तिसम्बद्धः यः विसर्गः तस्य बहुलं सकारादेशः भवति इति अस्य सूत्रस्य अर्थः। क्रमशः एकैकम् उदाहरणं पश्यामः। पतिशब्दे परतः उदाहरणं पश्यामः। वाचस्पतिं विश्वकर्माणं। वाचस्पतिमिति व्याख्याता कथयति तत्पुरुषे कृतिबहुलमिति षष्ठ्यलुकु नाम समासः एव अयं, परन्तु तत्पुरुषे कृतिबहुलम् इत्यनेन षष्ठ्याः प्रकृते अलुक् ज्ञातव्यः। षष्ठी अत्र सुबोधातुप्रातिपदिकयोः इत्यनेन न लुप्यते इति भावः। सम्यक्। ततः उदाहरणान्तरं द्रष्टव्यम्। अग्रिमः शब्दः पुत्रशब्दः वर्तते खलु। दिवस्पुत्राय सूर्याय। अत्रापि गत उदाहरणवत् यथा वाचः इति षष्ठी आसीत्, षष्ठ्याः विसर्गः नाम वाचः पति इति भवति खलु। वाचस्पतिः भवति, ङसः अस् अवशिष्यते। वाचस् इत्यत्र सस्य ऋत्वस्य विसर्गः, तस्य विसर्गस्य प्रकृतसूत्रेण सत्वं भवति। वाचस्पति इति भवति इति भावः। समीचीनं। ततः दिवस्पुत्राय सूर्याय, तत्र दिवः पुत्राय इति भवति। षष्ठ्याः एव अत्र विसर्गः अस्ति। अस्यापि सत्वं प्रकृतसूत्रेण षष्ठ्याः पतिपुत्रपृष्ठपारपदपयस्पोषेषु इत्यनेन सूत्रेण भवति इति। ततः पतिपुत्रपृष्ठशब्दे परतः उदाहरणं वर्तते। दिवस्पृष्ठं बन्धमानः। अत्रापि दिवः पृष्ठम् इति भवति। विसर्गः एषः षष्ठीविभक्तेः एव वर्तते। अस्य सत्वं भवति दिवस्पृष्ठं बन्धमानः। ततः तमसस्पारमस्य, पारशब्दे परतः विसर्गस्य सत्वस्य इदम् उदाहरणं। तमसः पारम् अस्य, तमसः पारम् इति स्थितिः भवति। तत्र तमसः इति तमसशब्दस्य षष्ठीविभक्तेः एकवचने भवति। तस्य एव च अयं विसर्गः ऋत्वादिकं कृत्वा लब्धः भवति। अतः अस्य सत्वं भवति तमसस्पारम् अस्य। समीचीनं। ततः
पदशब्दे परतः उदाह्रियते परिवीत इळस्पदे। तत्र इळः पदे इति स्थितौ इळः इत्यपि षष्ठीविभक्तेः विसर्गः वर्तते। इळ् इति शब्दात् ङस् प्रत्यये सति इळः इति सिद्ध्यति। अतः इळः पदे इत्यवस्थायां विसर्गस्य स्थाने सत्वम् इळस्पदे इति सिद्धं भवति। सम्यक्। ततः पय इति शब्दः अस्ति अग्रे। पयस् शब्दः। तत्र किम् उदाहृतं? दिवस्पयो दिधिषाणाः। तर्हि दिवः पयः, दिवः इति षष्ठ्याः विसर्गः, अतः प्रकृते विसर्गस्य स्थाने सत्वं भवति। दिवस्पयो दिधिषाणाः इति सिद्धं भवति। अन्तिमः शब्दः वर्तते पोष इति। पोषसम्बद्धम् उदाहरणं वर्तते रायस्पोषं यजमानेषु इति। तर्हि रायः पोषं, प्रकृते रायः इत्यत्र यः विसर्गः सः षष्ठीविभक्तिसम्बद्धः विसर्गः भवति। अतः अस्य विसर्गस्य स्थाने सत्वं भवति। रायस्पोषं यजमानेषु, रायस्पोषम् इति च सिद्धं भवति। इति अस्ति अत्र कश्चन विशेषः। एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं भवति इडायावा इति। तत्र इडायाः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। वा इति अव्ययपदं भवति। षष्ठ्याः पतिपुत्रपृष्ठपारपद पैस्पोषेषु इति सूत्रात् इति समग्रं सूत्रं। छन्दसि वाप्राम्रेडितयोः इति सूत्रात् छन्दसि सोपदादौ इत्यतः सः विसर्जनीयस्य सः इत्यतः विसर्जनीयस्य संहितायां पदस्य एते अधिकाराः अत्र लभ्यन्ते। सम्यक्। तत्र कः सूत्रार्थः इति चेत् तत्र मूले तु उक्तं किं पतिपुत्रादिषु परेषु, नाम पतिपुत्रादयः ये शब्दाः गतसूत्रे परिगणिताः ते एव अत्रापि परतः भवेयुः। इडाशब्दात् विहिता या षष्ठीविभक्तिः, तत्सम्बद्धः यः विसर्गः, तस्य विसर्गस्य स्थाने सकारादेशः भवति एतेन सूत्रेण। सम्यक्। तत्र उदाहरणं पश्यामः। इळायास्पुत्रः, इळायाः पुत्रः, इळायास्पदे, इळायाः पदे, एवं खलु। वा इति विकल्पग्रहणं प्रकृतेव सूत्रे कृतं वर्तते खलु। अतः विकल्पेन अत्र रूपाणि भविष्यन्ति। दीक्षितस्य ग्रन्थे उदाहरणेन ज्ञायते यत् सः प्रकृते इळा इति ळ इति वर्णस्य पाठं मनुते इति। अतः तत्र इळायास्पुत्रः, नाम तत्र इळा शब्दात् षष्ठीविभक्तेः एकवचने लतायाः इति वत् इळायाः इति भवति। पुत्र इत्यादिशब्देषु परतः सत्वं भवति। सत्व अभावपक्षे इळायाः पुत्रः, इळायास्पदे, इळायाः पदे इति विकल्पेन उदाहरणं भवति। इमानि उदाहरणानि प्रकृते भवन्ति। समीचीनम्। अग्रे अत्र एकं सूत्रं पूर्वं पठितं स्मर्यमाणं वर्तते। निसस्तपतावनासेवने, तस्य अर्थः स्वयमेव उच्यमानः अस्ति। निसः सकारस्य मूर्धन्यादेशः स्यात्। तत्र उदाहरणं च कथयति। निष्टप्तं रक्षो निष्टप्ता अरातयः। निस् तप्तं, निष्टप्तमत्र निस्तप्तं। निसः सकारस्य ऋत्वं विसर्गः, यः विसर्गः वर्तते तस्य विसर्गस्य सत्वं भवति।
नैव यः सकारः वर्तते तस्य सकारस्य एव साक्षात् मूर्धन्यादेशः। अतः निष्तप्तं ष्टुत्वं भवति। निष्टप्तं रक्षो निष्टप्ता अरातयः। अपि च आसेवनार्थे गम्यमाने एव इदं भवति। सूत्रं पूर्वं पठितमस्ति इदम्। आसेवने किं निस्तपति। अत्र आसेवनार्थः नास्ति इति कृत्वा सकारः तथैव तिष्ठति। पुनः पुनः तपति इत्यर्थः इति भवति। समीचीनम् इति तत्र षत्वविधिः अत्र स्मारितः। इतः अग्रे नाम मूर्धन्यविधिः, इतः अग्रे विधानं करिष्यते सूत्रैः, तदग्रिमे पाठे पठिष्यते। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। व्याख्याता किं कथयति? निसस्तपता आसेवनं पौनःपुण्यम्। आसेवनं पौनःपुण्यं ततः अन्यस्मिन् इत्यर्थः। अनासेवने अर्थे सम्यक् भवतु। तत्स्पष्टमेव अस्ति। अतः पूर्वमपि इदं सूत्रम् अस्माभिः पठितमस्ति। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहृदिवन्तोऽष्टुय्यमानोऽप्य गुणो विभुर्विजयतेतराम्। एवञ्च वैदिक्यां प्रक्रियायाम् अष्टमस्य अध्यायस्य अस्माकं क्रमे पञ्चम एष पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।